एकात्मा जन्म मृत्युजरातिकः भूर्भुवस्वस्तु नस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभुक्यज्ञभुक्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्य अन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनस्वष्टा क्षितिसः पापनाशनः शङ्खबृह्नन्दकी चक्री साग्रधन्या गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृह्नन्दकी चक्री साग्रधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणाय नमो नमः इति वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु।